अथ श्री दुर्गा सप्तशती अष्टमोऽध्याय ध्यानम्। ओम अरुणां करुणातरंगिताक्षिं धृतपाशाङ्कुशबाणचापहस्ताम् अनिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वर ततः कोपपराधीनचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिनिर्यान्तु स्वबलैर्वृताः कोटिवीर्यानि पञ्चाशदसुराणां कुलानि वै शतङ्कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्या कालकेयास्तथासुरा युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुर्भिर्वृतः अयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं ज्यास्वनेह पूरयामास धरणी गगनान्तरं ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृहन्यत् धनुर्या सिंहघण्टानां नादा पूरितदिगम्मुखा निनादैरभीषणेः काली जिज्ञे विस्तारितानना तं निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोषेः परिवारिता एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेशगुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपेश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वद्देव हि तच्छक्तिर्सुरान् योद्धुमाययो हंसयुक्तविमानाग्रे साक्ष्यसूत्रकमण्डलु अयाता ब्रह्मणः शक्ति ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्ति गरुडोपरि संस्थिता शंखचक्रगदा सारङ्खड्गहस्ताभ्युपाययो यज्ञवाराहमतुलं रूपं या बिभ्रतो हरे शक्तिसाप्याययो तत्र वाराहिं बिभ्रति तनुं नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षे क्षिप्तनक्षत्रसंहति वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तां सुराः शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी सा चाह धूम्रजटिलमीशानं पराजिता दूत त्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत् बलावलेपादथ चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत् तृप्यन्तु मक्षिवाः पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता ते अपि श्रुत्वा वचो देव्याः सर्वाख्यातं महासुराः अमरसा पूरिता जगमुर्यत्र कात्यायनी स्थिता ततः प्रथमेवाग्रे सरसक्यत्युष्टिवृष्टिभिः ववर्षुरुद्धतामरसास्तां देवी ममरारय सा चातान् प्रहितान् वानान् शूलशक्तिपरस्वधान् चिक्षेदलीलयाधमात् धनुर्मुक्तेर्महेर्षुभिः तस्यागर्तस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथिताश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्मधावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्या जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिस्पातेन सत्सो दैत्यदानवाः पेतुर्विदारिताः पृथिव्यां रुधिरोघप्रवर्षिणः
तुण्डप्रहारविध्वस्ता द्रष्टाङ्गच्छत् वक्षसः वाराहमूर्त्या न्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजो नादापूर्णदिगम्बरा चण्डाटहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चखादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नैरसुरदेवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरो रक्तबिन्दुर्यदा भूमौ पतति यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः यूधे स गदापाणिरिन्द्रशक्त्या महासुरः ततश्चन्द्री स्ववज्रेण रक्तबीजं ताडयत् पुलिसेना हतस्यासु बहुशुश्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषाया जातास्तदीर्जबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन छतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः गदया ताडयामास इन्द्रितं सुरेश्वर वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवेः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरे शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादित्य सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादेविर्भुवि पपातयो वै रक्तोघस्तेन सक्षत्सोऽसुराः तैश्चासुरास्त्रिकवशम्भूतैरसुरे सकलं जगत् व्याप्तमासीत्ततो देवा भयमा जगमुरुत्तमं तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीक्ष त्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्य क्षीणरक्तो गमिष्यति भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेनाभिजघान तं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वाजघानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदपातोऽल्पिकामपि तस्या हतस्य देहात्तु बहुशुश्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्पृच्छति मुखे समुद्गता यस्या रक्तपातान् तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण वाणैर्शिभिरिष्टिभिः जघान रक्तबीजं तं चामुण्डा पितशोणितं स्वपपात महीपृष्ठे शस्त्रसंगसमाहत निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता शृङ्मदोद्धतः ओं श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये अष्टमः ओं तत्सत्।